श्री राघवेंद्र अष्टाक्षरस्तोत्रम् गुरुराजाष्टाक्षरं स्यात् महापातकनाशनम् एकैकमक्षरं चात्र सर्वकाम्यार्थसिद्धिदम् रकारोच्चारणमात्रेण रोगः निर्न संशयः घकारेण बलं पुष्टि आयुः तेजश्च वर्धते वकारेणात्र लभते वाञ्छितार्था न संशयः द्रकारेण घराशिस्तु द्राव्यते द्रुतमेव हि यकारेण यमद्बाधो वार्यते नात्र संशयः नकारेण नरेन्द्राणां पदमवाप्नोति मानवः मकारेणैव माहेन्द्रा मैश्वर्यं याति मानवः गुरोर्नाम्नश्च माहात्म्यम् अपूर्वं परमाद्भुतम् तन्नामस्मरणादेव सर्वाभीष्टा प्रसिद्ध्यति तस्मिन्नित्या पठेद्भक्त्या गुरुपादरतः सदा। श्री राघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः सर्वान् कामान् अवाप्नोति नात्र कार्या विचारणः। अष्टोत्तरशतावृत्तिं स्तोत्रस्यास्य करोति यः तस्य सर्वार्थसिद्धिः स्यात् गुरुराजप्रसादतः। एतदष्टाक्षरस्यात्र माहात्म्यं वेति कः पुमान् पठनादेव सर्वार्थसिद्धिर्भवति नान्यथा। स्वामिना राघवेन्द्राख्य गुरुपादाब्जसेविना कृतमष्टाक्षरस्तोत्रं गुरुप्रीतिकरं शुभम्। इति श्रीजगन्नाथदासविरचित श्रीराघवेन्द्र अष्टाक्षरस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु।